ओह <coughs> <coughs> एकदन्तं महाकायं तप्तकाञ्जनसन्निभं लम्बोदरं विशाराक्षं वन्देहं गणनायकम् सरस्वती नमस्तुभ्यं वरदि कामरूपिणीं विद्यारम्भं करिष्यामि सिद्धर्भपतु मे सदा गुरु प्रमाण गुरु वेश्नु गुरु देवो महिष्वरा गुरु साचार परम धर्म दशमे से गुरवी नमः <coughs> रक्ताभम् त्रिनेत्रा मरुनिमवसनाम रक्तादारंगरम्याम हास्तां भोजयिष्य पाशां गोषा मधन धनुष्य आ विनोक्तुङ्गवक्षोरुकविगृहत्तारहारोज्ज्वलन्तीं ध्यायेधम्भोरुहस्तां मरुणिमवसनां ईश्वरीं ईश्वराणाम् <coughs> शांतकारं भुजगशयनं पद्मनाभं सुरेशम् विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगीकृत्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम् वन्दे शम्भु शम्भुपुमापतिं सुरगुरुं वन्दे जगत्कारणं वन्दे पन्नगभूषणं मृगधरं वन्दे पशूनां पतिं वन्दे सूर्यशशाङ्गवन्निनयनं वन्दे मुकुन्दप्रियं वन्दे भक्तजनाश्रयं जरदं वन्दे शिवं शङ्करम् श्रीलितासहस्रनामस्तोत्रं प्रारभ्यस्य श्रीलितासहस्रनामस्तोत्रमहामन्त्रस्य वशिन्यादिवाग्देवतार्षय अनुष्टुप्छन्द श्रीलितापरमेश्वरी देवतां श्रीमद्भाग् श्रीमदवागवकूटे बीज मध्यकूटेतिशक्तिशक्तिकूटे कीलक मूल प्रकृति ध्यान श्रीलित महात्रिपुर सुंदरी प्रसाद सिद्धिद्वार सकलचिंतिता जपे विनियोग सिन्धूरारुणविग्रहं त्रिणयनं माणिक्यमौलिस्फुरत्तरानायकशेखरां स्थितमुखीमापीनवक्षोरुहां पाणिभ्यामणिपूर्णरत्नचषकं रक्तोत्पलं बिभ्रतिं सौम्यां रक्तघटस्तरक्तचरणां ध्यायेत् परामम्बिगाम् ध्यायेत्पद्मासनस्तां विकसितवदनां पद्मपत्राय दाक्षीं हेमाम्बां पीतवस्त्रां करकरितरसद्धेमपद्मां वराङ्गीं सर्वालङ्कारयुक्तां सततमभयदां भक्तनम्रां भवानीं श्रीविद्यां शान्तमूर्तिं सकलसुरनुतां सर्वसम्पत्प्रदात्रीम् स गुङ्कुमविलेपनामळिकचुम्बिकस्तूरिगं समन्दहसि देक्षणां सशरचापपाशाङ्कुशम् अशेषजनमोकिनी अरुणमाल्यभूषाम्भरां जपाकुसुमभासुरां जपविधवो स्मरीदम्बिकाम् अरुणां करुणातरङ्गिताक्षिं धृतपाशाङ्कुशपुष्पपाणचापम् अणिमाधिभिरावृतं मयूखैमित्येव विभावै भवानी श्रीललितासहस्रनामस्तोत्रो श्रीमाता श्रीमहाराज्ञी श्रीमत्सिंहासनेश्वरी चिदग्निकुण्डसम्भूता देवकार्यसमुद्यताम् चतुर्बाहु उद्धिर्भानुसहस्राभाचतुर्बाहुसमन्वितां रागस्वरूपपाशाढ्याक्रोधाकाराङ्गुशोज्ज्वरं मनोरूपेषु कोदण्डा पञ्चतन्मात्रसायका नियरुणप्रभापुरमज्जद्ब्रह्माण्डमण्डलं चम्पक शोकपुन्नागसौगन्धिकलसर्कचा कुरुविन्दमणिश्रेणीकनत्कोडीरमण्डितम् अष्टमीचन्द्रविभ्राजतलिकस्तलशोभिता मुखचन्द्रकळङ्गाभमृगनाभिविशेषक वदन स्मरमाङ्गल्यगृहतोरणचिल्लिकां वक्त्रलक्ष्मीपरीवाहचलन्मिनाफलोचनं नवचम्बकपुष्पाभनासादण्डभिराजितं तारकान्तिरस्कारिनासाभरणभासुर कदम्बमञ्जरिक्लिप्तः कर्णपूरमनोहरं ताडङ्गयुबीभूतस्तपनोढुभमण्डलं ता पत्परागशिरादर्शपरिभाविकपोलभो नवविद्रुमभिम्भश्रीन्यः कारिदनच्छदं शुद्धविद्याङ्कुराकारद्विजपङ्क्तिद्वयोज्ज्वलं कर्पूरवीडिकामोदसमाकर्षिधिगन्धरम् निजसल्लापमाधुर्यभिनिर्भर्सितकच्छभि मन्दस्मितप्रभावोरमज्जत्कामेशमानसम् अनाकलितसादृश्यच्चुभुगश्रीविराजितं कामेशभद्रमाङ्गल्यसूत्रशोभितकम्धरं कनकाङ्गदकेयूरकमनीयभुजाुतं यत्नग्रैवेयचिन्ताकलोजमुक्ताफलान्वितम् कामेश्वर प्रेमरत्न मणिप्रभस्तनी नाभ्यालबालाफलुजी लक्षताधारदा सुन्ने मध्यम स्तनभारद्यप्टवलित्र अरुणारुण कौसुम भवस्त्र भास्वोत्कीत रनगिंगिणी गम्य रामषिता कामेश ज्ञातसौभाग्यमार्धपौरुद्वयान्वितं माणिक्यमगुडाकारजानुद्वयविराजितम् इन्द्रगोपपरिक्षिप्तस्परदूणाभजङ्गिका गूढुल्पा कोपपृष्ठजयिष्णुप्रपदान्वितं नगदीधिच्छन्नमज्जनतमोगुणां पदद्वयप्रभातालपराकृतसरोरुहाम् शिंजान मणिमजीरमंडित श्रीपदाबुज मरिमंदगमना महारवण्यशेवधि सर्वणान शिव सर्वाभरणूषित शिव शिवस्वाधीन वल्लभ सुमेरुम्यशृस्त श्रीमनगर नायक किंदमिकातस्ता पंच ब्रह्मादन स्थित महापद्माडवीसंस्था कदम्बवनवासिनीं सुधा सुधासागरमध्यस्थं कामाक्षी कामदायिनीं देवर्षिगणसङ्घातस्तूयमानात्मवैभवां भण्ढसुरवधोद्युक्तशक्तिसेनासमन्वितं सम्बल्करिसमारूढ सिन्धुरव्रजसेविदाम् अश्वारूढाधिष्ठिताश्व कोटिकोटिभिरावृता चक्ररथारूढ़ सर्वायुष पिष्कृत जय चक्ररथारूढ़ मंत्रिणी परिसेविता गिरीचक्ररथारूढ़ दंडनाथा पुरस्कृत जालिनीक्षिप्त वनिप्राकार मध्य भंडसैन्यवधोत्युक्त शक्ति विक्रमहर्षिता भण्डपुत्रवधोद्युक्त बालाविक्रमनन्दितां मन्द्रिण्यम्बा विरचित विषङ्घवधतोषितां विशुक्रप्राणकरण वाराही वीर्यनन्दितां कामेश्वरमुखालोक का कल्पित श्रीगणेश्वरं महागणेशनिर्भिन्न विघ्नयन्त्रप्रहर्षितं भण्डसुरेन्द्रनिर्मुक्त शस्त्रप्रत्यस्त्रवर्षिणीम् कराङ्गुलिनखोत्पन्न नारायणदशाकृति महापाशुपदास्त्राक्ति निर्धग्धासुरसैनिकान् कामेश्वरास्त्र निर्धग्धस भण्डासुरशून्यकां ब्रह्मोपेन्द्रमहेन्द्रादिदेवसंस्तुतवैभवं हरनेत्राक्तिसन्दग्ध कामसञ्जीवनौषधि श्रीमद्वाग्भवकूटैकस्वरूपमुखपङ्गजाम् कण्ठा तक परि पर्यंत मध्य कोड स्वरुपिणी शक्ति कोड एक तापन्ना कृत्यशोभा मंत्रात्मिका मूल कूड़त्रय काले कुला अमृतय रसिका गुला संकेत पालिनी कुलांगना कुलांदस्था कौलिनी कुला योगिनी अकुला समयांदस्था समयाचार तपरम मूलाधारैकनलया ब्रह्मग्रन्थिविभेदिनीं मणिपूरान्तरुदिता विष्णुग्रन्थिविभेदिनीम् आज्ञाचक्रान्तराळस्तारुद्रग्रन्थिविभेदिनीं सहस्राराम्भुजारूढा सुधासाराभिवर्षिणीं तडिल्यता समरुचिषट्चक्रोपरि संस्थितां महाशक्तिकुण्डलिनी विषतन्दुतनीयसीम् भवानी भावना भद्र प्रिया भद्रमूर्त भक्त सौभाग्यदायिनी भक्ति प्रिया भक्तिगम्यावश्या भयापहा शाभवी शारदाराध्या शर्वाणी शर्मदायिनी शांगरी श्रीकरी स्वाधी शरचंद्र चादोधरी शान्तिमदी निराधारा निरञ्जना निर्लेपा निर्मला नित्यां निराकारा निराकुला निर्गुणा निष्कलाशान्तां निष्कामा निरुपप्लवं नित्यमुक्ता निर्विकारा निष्प्रपञ्चा निराश्रया नित्यशुद्धा नित्यबुद्धा निरवत्या निरन्तरा निष्कारणा निष्कळङ्का निरुपाधिर्निरीश्वरान् निरागारागमथना निर्मदा मदनाशिनीं निश्चिन्ता निर्मोहा मोहनाशिनी निर्ममा निष्पापा निष्क्रोधा निष्पापनाशिनीं निर्लोभा लोभनाशिनी निःसंशया संशयाग्निं निर्भवा भवनाशिनी निर्विकल्पा निराभाधा निर्भेदा निर्भेदादनाशिनी निर्नाश मृत्युमधनीक्रिया निष्प्रह निला नीलचुकुरा निरपायारतया दुर्लभा दुर्गमा दुर्गा दुखह सुखप्रदम दुष्ट दूरा दुराचारशमनी दोषवर्जिता सर्वज्ञा सांद्रकूण वर्जित सर्वशक्तिमयी सर्वंग सत्क्रदेशरी सर्वयी सर्वंत्रस्वू सर्वयंत्रात्मका सर्वतंत्रूप मनोन्मनी महेश्वरी महादेवी महालक्ष्मि महारूपा महापूज्य महापातकनाशिनी महामाया महासत्म महारदी महा महाभोगा महेश्वरी महावीर महाबल महातंद्रा महामंद्र महा महायद्र महासन महाभैरव महाभैरवपूजिता महेश्वर महाकल्प महातांडव साक्षिणी महाकाशम शील महात्रिपुर सुंदरी चतष्टुपचारा चतुष्टि कलामयी महाचुद्ठिकोटि योगिनी गणसे मनु विद्या चंद्र विद्या चंद्रमंडलम काम चारुहासा चारु चारुचंद्रकलाधर चक्रराज चराचर जगन्नाथ चक्रराज जेतना पार्वती पद्मनयना पद्मराग साम्रभ पंच प्रेदासनाशीना पंच ब्रह्मस्वू चिन्मयी परमांद विज्ञानिणी ध्यानध्याय धर्म विवर्जिता जागिरीणी स्वंती तैजा सात्मिक सुप्ता प्राच्त्मिक सर्वस्था विवर्जिता सृष्टिकर्तृब्रह्म गोत्री रूपिणी संहारिणी रुद्र रूप धनगरीश्वरी सदा शिवानुग्रहदा पंचकृत्यपरायण भानुमंडल मध्यस्थ भैरवी भगमालिनी पद्मासना भगवती पद्मनाभ सहोदरी उन्मेष निमिषोत्पन्न विपन्न भुवनावली सहर्ष सहस्राक्षी सहस्रपाद आ ब्रह्मकीर्ति जननी वर्ण विधायिनी निय यज्ञ रूप निकमा पुण्या पुण्य भज प्रदा श्रुति सीमंत सिंधु री कृता पादाक्ष जुलिकं सगला कम शुक्ति संपुड मोक्ति पुरुषार्थ प्रदा पूर्ण भोगिनी भुवनेश्वरी अंबिका अनादि हरिब्रह्मेन्द्रसेवितां नारायणी नादरूपाप्नामरूपविवर्जितां हृङ्गारी श्रीमतीहृद्यां ह्येयोपादेयवर्जितां राजराजार्चिता राज्ञीं रम्या राजी राजी राजीवलोचनां रञ्जिनीरमणीरस्यािणीमेखलां रमाराजेन्दुवदनां रदिरूपा रतिप्रियाम् रक्षागरी राक्षसक्तिं रामारमणलम्बडां काम्या कामकलारूपा कदम्बकुसुमप्रियां कल्याणी जगदी गन्धा करुणारससागरां कलावधिकलाराभ कान्ता कादम्बरीप्रियां वरदावमनयनां वारुणीमदविक्वलां विश्वाधिका वेदवेद्यां इन्ध्याचलनिवासिनीं विधात्री वेद जननी विष्णु माया विलासिनी क्षेत्र स्वरूपा क्षेत्रेषी क्षेत्र क्षेत्रज्ञपालिनी क्षय वृद्धि विनिर्मुक्तं क्षेत्रपाल समर्चितां विजया विमरा वंद्या वंदारुजन वत्सलम् वाग्वादिनी वामकेशी वर्णि मंडल पशुपाश विमोतिनी संवर्द्धा शेष पाषण्डा सदाजारप्रवर्तिगम तापत्रयाति संदप्तसमाक्लादनं चंद्रिगम तरुणितापशारथ्या तनुमध्यातमोभा किदिस्तर पदर्च्यर्था किदेगरसरुपिनि स्वस्पानं दलवी भोदा ब्रह्माद्यानं धसंतदी